समध्वञ्च सर्वान् निर्मद मे गृहात् గోవింద గోవింద नमस्तीता महादेवी साक्षाल्लक्ष्मी प्रदायिनी वसुधातनये मातः जानकी प्रार्थयाम्यहम् मांगल्यसूत्रं रामेण युष्मत्कण्ठसमर्पणे नियोजितोर्पजां यद्य स्वीकुरुत्वं महीसुते राजावरुणात् ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रस्याग्निश्च राष्ट्रं धारयताम् ध्रुवम् शुभमुहूर्तो अस्तु सुप्रतिष्ठितमस्तु
जगपामो सम्प्रहामि पादशारत्ती सदा भवति महनीय गुणात्मने चक्रवर्तिधनाय सार्वभौमाय मङ्गलम् वेद वेदान्त वेद्याय मेघश्यामलमूर्तये मोहनरूपाय विष्णुकाय मङ्गलम् मुष्कयोर्दधात्सवम् कामस्कतृप्तिमानन्दम् तस्याग्ने भाजये हमा मोदः प्रमोदानन्दः मुष्कयोर्निहस्तवः श्रुत्वे भगामस्य तृप्याणि दक्षिणानां प्रतिगृहे కళ్యాణమమ్మ కళ్యాణమమ్మ